विद्यावाचस्पतिवर्याणां श्री पंडित मधुसूदन जी ओझा महोदयानाम् अन्येषामपि ग्रन्थानां भूमिकायाम् ईषत् अवलोकनम् अभवत्। तदाधारेण संक्षेपतया इदम् अवगतं यत् इमे आचार्याः विमर्शन पद्धत्या समीक्षां विधाय दार्शनिकसिद्धान्तानां विभिन्नग्रन्थैः प्रतिपादनं कृतवन्तः। शारीरिकदर्शनस्य आलोचनात्मकः अयं ग्रन्थः यः वर्तते, तस्मात् ग्रन्थात् दशमं प्रकरणं स्वीकृत्य अध्यायं स्वीकृत्य षोडशपतिपदार्थनिरुक्तिः इत्यस्मिन् विषये किञ्चित् वक्तव्यमिति सूचितमासीत्। तदाधारेण यदा प्रकरणमिदम् अवलोकितं, सारांशतः वक्तुम् एतत् शक्यते यत् ब्रह्मसूत्राणां यत् स्वरूपं वर्तते, येन क्रमेण ब्रह्मसूत्राणि तत्तत् तत्त्वप्रतिपादकानि सन्ति, तेषां सर्वेषामपि यः अधिकरणविभागः पूर्वाचार्यैः कृतः वर्तते, क्वचित् तदनुसृत्य, क्वचिच्च स्वाभिमतं, क्वचिच्च चिन्तनपुरस्सरं एका विशिष्टा योजना अत्र अस्माभिः अवलोकयितुं शक्यते। दशमं प्रकरणमत्र षोडशपदिपदार्थनिरुक्तिः इति प्रकरणनाम्ना दत्तमस्ति। तस्य तात्पर्यार्थः एवं वर्तते यत् ब्रह्मसूत्रे षोडशपादैः ये पदार्थाः प्रतिपादिताः तेषां निरुक्तिः अर्थात् निर्वचनमिति। भगता व्यासेन यानि ब्रह्मसूत्राणि प्रणीतानि तत्र चत्वारः अध्यायाः सन्ति। प्रत्येकम् अध्याये चत्वारः पादाः सन्ति। एवम् आहत्य षोडशपादाः भवन्ति। एतेषां षोडशपादानां या षोडशपदी वर्तते, तेषु षोडशपादेषु च ये पदार्थाः निरूपिताः तेषां निरुक्तिः निर्वचनम् अत्र षोडशपतिपदार्थनिरुक्तिर्नाम प्रकरणे, दशमप्रकरणे आचार्यैः मधुसूदन ओझावर्यैः अत्र निरूपिता अस्ति। वस्तुतः ब्रह्मसूत्रस्य प्रत्येकमपि अध्यायस्य एकैकं नाम वर्तते। तेन आधारेण एव अत्रापि आचार्यवर्यैः सः क्रमः अनुसृतः, किन्तु नाम निर्धारणे विशेषः कश्चन प्रभावः तेषां स्वाध्यायस्य स्वचिन्तनस्य अस्माभिः दरीदृश्यते। यथा ब्रह्मसूत्रस्य अध्यायस्य प्रत्येकमपि अध्यायस्य एकैकं नाम वर्तते। यथा प्रथमाध्यायः समन्वयाध्यायः, तदनु अविरोधाध्यायः, तदनु साधनाध्यायः, एवं फलाध्यायः इति आहत्य चत्वारः अध्यायाः सन्ति। प्रत्येकस्मिन्नपि अध्याये चत्वारः पादाः सन्ति। यथा प्रथमाध्याये स्पष्टब्रह्मलिङ्गयुक्तानां वाक्यानां विचारः, तदनु अस्पष्टब्रह्मलिङ्गयुक्तानां वाक्यानाम् उपास्य ब्रह्मविषयाणां वा विचारः। तृतीयपादे अस्पष्टब्रह्मलिङ्गयुक्तानां वाक्यानां ज्ञेय ब्रह्म विषयाणां विचारः। चतुर्थपादे च प्रधानविषयत्वेन संदिग्धानाम् अव्यक्त अजादिपदानां च चिन्तनम्। एवं प्रकारेण चतुर्षु पादेषु समन्वयाध्यायः निरूपितः अस्ति। तामेव परिपाटिं परिपालयन्तः इमे आचार्याः शारीरिकविमर्शे अध्यायस्य नामकरणम् एवं व्यदधुः। ईश्वरानुगतशब्दसमन्वयः इति नामकः प्रथमाध्यायः। ईश्वरानुगतशब्दसमन्वयाध्यायो नाम पदविवेचनाध्यायः प्रथमः। तत्र च चत्वारः पादाः। निरूढशब्दपादो नाम भूतेश्वरसाधारणपदविवेचनापादः। तदनु विशेषणशब्दपादो नाम जीवेश्वरसाधारणपदविवेचनापादो द्वितीयः। पराश्रयशब्दपादः इति नाम्ना विचालिपदविवेचनापादः तृतीयः पादः। अपि च प्रधानशब्दपादो नाम परगृहीतपदविवेचनापादश्चतुर्थः। इत्थं ये विचाराः ब्रह्मसूत्रस्य प्रथमाध्याय समन्वयाध्याये स्पष्टब्रह्मलिङ्गयुक्तानां वाक्यानां विचारः यः प्रथमपादे विचारितः प्रतिपादितः, तस्मिन् स्थाने निरूढशब्दपादो नाम भूतेश्वरसाधारणपदविवेचनापादः इति नामकरणं विधाय ईश्वरानुगतशब्दसमन्वयाध्यायः इति इतोपि सुस्पष्टं तैः नामकरणं विहितं वर्तते। समन्वयः, कस्य समन्वयः इति चेत् ईश्वरानुगतशब्दसमन्वयः अस्मिन् अध्याये प्रतिपाद्यते। याः श्रुतयः, यानि उपनिषद्वाक्यानि तत्र ईश्वर प्रतिपादकानि सन्ति, तेषाम् ईश्वरानुगतशब्दानां समन्वयः एतस्मिन् अध्याये विधीयते। तत्र च
स्पष्टब्रह्मलिङ्गयुक्तानां वाक्यानां विचारः यः वर्तते, यानि वाक्यानि याश्च श्रुतयः इत्थं विषयं प्रतिपादयन्ति, तेषां सङ्कलं विधाय निरूढशब्दपादो नाम भूतेश्वरसाधारणपदविवेचनपादः इति क्रमेण तैः चत्वारः पादाः प्रथमाध्याये दर्शिताः। एवम् अग्रेपि द्वितीयः यः अध्यायः वर्तते, ब्रह्मसूत्रस्य अविरोधाध्यायः इति यः अध्यायः वर्तते, तत्र शारीरिकविमर्शे ईश्वरानुगतशब्दसमन्वयः इति प्रथमाध्यायं प्रतिपाद्य, तदनु दर्शनसमन्वयाध्यायः इति नामकरणं विहितमस्ति। अर्थात् अविरोधाध्यायस्य दर्शनसमन्वयाध्यायः इति नामकरणं कृत्वा, ये च ब्रह्मसूत्रे द्वितीयाध्याये अविरोधाध्याये चत्वारः पादाः सन्ति, यथा वेदान्तसमन्वयविरोधपरिहारः प्रथमपादे प्रदर्शितः द्वितीयाध्यायस्य, साङ्ख्यादिमतानां खण्डनादि दुष्टत्वप्रदर्शनं यत् कृतं वर्तते तर्कपादे, यच्च तृतीयपादे पञ्चमहाभूतजात्यदाश्रुतीनां विरोधपरिहारः प्रदर्शितः, यत्र च चतुर्थपादे लिङ्गशरीरश्रुतीनां विरोधपरिहारः प्रदर्शितः, सोऽयं विषयः दर्शनसमन्वयाध्याय नाम्ना अध्याये आक्षेप मतान्तर विरोधाभासः प्राणस्थितिपादः इति चतुर्षु पादेषु प्रतिपादितः दृश्यते। तदनु तृतीयाध्याये ईश्वराधीन कर्तव्य जीवधर्मत्व विवेचनं यत्किंचित् विहितं वर्तते ब्रह्मसूत्रस्य तृतीयाध्याये। गत्यागति चिंता वैराग्य निरूपणं प्रथमपादे, तत्त्वपदार्थादिशोधनं द्वितीयपादे, परापर ब्रह्म विद्या गुणोपसंहारः तृतीयपादे, निर्गुण विद्यायाः मत्तरंग बहिरंग साधना विचारः यः चतुर्थपादे विचारितः, तस्मिन् स्थाने शारीरिक विमर्शे मृत्युजन्म प्रबोधावस्था, स्वप्न प्रयावस्था, जीवमुक्त्यवस्था, ईश्वरादि उपासनं, परमुक्त्यवस्था, इत्थं विद्यमानानां ब्रह्मसूत्राणां यः क्रमः अस्ति, तस्य क्रमस्य विशिष्टां योजनां विधाय सुलभावगमाय आचार्यैः षोडशपतिपदार्थनिरुक्तिर्नाम्ना एतस्मिन् दशमे प्रकरणे एते सर्वेपि विषयाः क्रमशः विचारिताः सन्ति, येषां संकलनं यद् वर्तते तत् संकलनं बोद्धॄणां कृते अत्यन्तं सुलभ अवगमाय निश्चितम् उपकरोति इति अत्र अवलोकनेनैव सुस्पष्टं भवति। यथा चतुर्थाध्यायः फलमध्यायः इति उच्यते, जीवाधीन कर्तव्यता जीवधर्म विवेचनम् इत्यादि वर्तते, तत्र जीवन्मुक्तिनिरूपणं परविद्याक्रमेण, उत्क्रान्तिगतिनिरूपणं क्रममुक्तिक्रमेण, सगुणविद्यावतः उत्तरमार्गाभिधानं गतिपर्याय इति नाम्ना, ब्रह्म प्राप्ति ब्रह्मलोकस्थितिनिरूपणं मुक्तावस्थात्मा इति नाम्ना, इत्थम् आदौ तावत् अहम् एतस्य प्रकरणस्य स्वरूपविवेचनम् अत्र उक्तवान् अस्मि। यत् सारांशतः एवं वक्तुं शक्यते यत् श्रुतिवाक्यानाम् अथवा सूत्राणां या योजना महर्षि बादरायणेन कृता वर्तते, तां योजनां स्वीकृत्य शिष्टतया समीक्षा पुरस्सरं संकलनं विधाय सूत्राणां क्रमशः क्वचित् क्रम परिवर्तनं च विधाय एवं प्रकारेण अध्याय विभागः कृतः वर्तते। तस्मात् षोडश पादेषु प्रतिपादिताः ये पदार्थाः सन्ति, तेषां पदार्थानां निरुक्तिः अत्र प्रामुख्येन क्रियते। निरुक्तिर्नाम इति आचार्याः मधुसूदनवर्याः स्वयमेव वदन्ति यत् ब्रह्ममीमांसा परिष्कार प्रकरणम् इति अर्थः। अर्थात् केवलं निर्वचनम् इति निरुक्तेः अर्थः इति नास्ति, अपि तु ये षोडश पदार्थाः सन्ति तेषां पदार्थानां कथं ब्रह्ममीमांसायां परिष्कारः कर्तुं शक्यते, कथं च निर्वचनं कर्तुं शक्यते इति क्रमेण एते सर्वेपि विषयाः तैः अत्र प्रतिपादिताः सन्ति। सम्प्रति एतेषाम् अध्यायानां साकल्येन प्रदत्ते समये तु प्रतिपादनम् अत्यन्तं कष्टकरमेव, यतः महान् विषयः एकैकस्मिन्नपि पादे प्रतिपादितः वर्तते। नैकानि ब्रह्मसूत्राणि सन्ति यत्र श्रुतिवाक्यानि एकैकमपि स्वतन्त्रं वाक्यार्थविचारं प्रतिपादयन्ति, तस्मात् समग्रमपि विवेचनं प्रदत्ते समये असम्भवम् इति हेतोः वैशिष्ट्यानि कानिचित् यानि सङ्गृहीतानि सन्ति तानि प्रतिपाद्य यथामति अत्र विषयस्य कृते न्यायं दातुं प्रयासं करोमि।
पश्यन्तु, यथा श्रुतिवाक्यानां समन्वयार्थम् आरम्भे ब्रह्मसूत्राणि यानि प्रणीतानि, तस्मात् वैशिष्ट्यमत्र किं द्रष्टुं शक्यते इति चेत् तत्तु समन्वयात् इति कृत्वा यत् आरम्भे एव ब्रह्मसूत्रे अस्माभिः सम्प्राप्यते, किन्तु समन्वयस्तावत् पश्चात् विद्यमानेषु अधिकरणेषु समन्वयः दर्शितः वर्तते ईश्वरे, किन्तु आचार्यैः येन क्रमेण समन्वयः आरब्धः वर्तते, आदावेव एतेषां सर्वेषामपि श्रुतिवाक्यानाम् आधारेण समन्वयः आदावेव दर्शितः वर्तते। तर्हि इदं प्राथम्येन समन्वयविचारः साकल्येन आरम्भे एव अस्माभिः द्रष्टुं शक्यते इति किञ्चित् अत्र वैशिष्ट्यम्। तत्पश्चात् जीवब्रह्मणोः विचारसमये द्वितीयाध्याये प्रथमाध्याये च यः विचारः प्रस्तुतः तत्र नाधिकं वच्मि, यतः आरम्भे एव महापात्रभागैः तस्मिन् विषये सुविस्तृतं व्याख्यानं प्रदत्तं वर्तते। तथापि किञ्चित् वैशिष्ट्यम् इदम् अस्माभिः अवलोकयितुं शक्यते यत् आचार्यवर्यैः प्रसङ्गानुगुणं विषयानुगुणं च स्वाभिप्रायपुरस्सरं मतप्रदर्शनं कृतं वर्तते। इत्थं नास्ति यत् सर्वत्रापि पूर्वाचार्याणां शङ्करादीनाम् अथवा रामानुजादिमतानां वा निराकरणं कृतम्, अपि च सर्वत्र तेषाम् अनुकरणमपि विहितम्, इत्थमपि नास्ति। विषयानुगुणं प्रसङ्गानुगुणं क्वचित् तेषां मतानि निराकृतानि अपि दृश्यन्ते, क्वचित् च स एव क्रमः आश्रितः अपि दृश्यते, यः क्रमः रामानुजभाष्ये वा शाङ्करभाष्ये वा प्रदर्शितः वर्तते। अतः समीक्षायाः अत्युत्कृष्टम् एकम् उदाहरणम् एतस्य ग्रन्थस्य आधारेण अस्माभिः सम्प्राप्यते इति अत्र वक्तुमिच्छामि। यथा ईश्वरमूलको जीवः इति कश्चन विषयः आरम्भे यः प्रथमाध्याये प्रतिपादितः वर्तते, तत्र अपि च यः शारीरकमीमांसायाम् ईश्वरनिरूपणप्राथम्यात् ईश्वरपूर्वकाः जीवाः इति सिद्धान्तः सङ्गृहीतो भवति। तथा हि समुद्रादुत्थिताभ्यो अद्भ्यो मेघवृष्टिद्वारा नानाविधप्रवाहोत्पत्तिवद् ऊष्मादीश्वरात् प्रवृत्ताभ्यः कलाभ्यो योगमाया सन्निवेशद्वारा नानाविधजीवा उत्पद्यन्ते इति कृत्वैवेषां जीवानाम् ईश्वरपूर्वकत्वसिद्धिः इति यत् प्रतिपादितं, तत्र आचार्याणां विशेषतया आग्रहः वर्तते यत् या समष्टिः पूर्वाचार्यैः प्रदर्शिता, तत्र मत वैभिन्यं प्रदर्श्य ते उपसंहारम् इत्थं कुर्वन्ति यत् स्वयंभूतानाम् अनाद्यनन्तप्रवाहानां जीवानां समष्टिरेवायम् ईश्वरः इति कृत्वा जीवपूर्वको असौ ईश्वरः इति केषाञ्चिदपि अपसिद्धान्तः प्रत्याख्यातो भवति। ईश्वरपूर्वकात्तु शारीरकानां जीवानाम् अस्यां शारीरिकमीमांसायाम् ईश्वरः प्रथमोऽपेक्षते इत्यतः प्रथमतोऽयम् ईश्वरो मीमांस्यते, अर्थात् प्रथमतोऽयं मीमांस्यते ईश्वरः इति कथनेन या समष्टिः शाङ्करभाष्ये प्रदर्शिता वर्तते तां निराकृत्य समष्टिः जीवः एव न तु ईश्वरः इति अभिप्रायः एतैः प्रदर्शितः वर्तते। अपि च ब्रह्मसूत्रेषु सम्प्रदायानुगुणं परम्परानुगुणम् आचार्यपरम्पराम् अनुसृत्य सिद्धान्तप्रतिपादनं विहितं दृश्यते तत्र तत्र भाष्यादिग्रन्थेषु, किन्तु इमे आचार्याः विशिष्य समन्वयं विधाय अपेक्षानुगुणं पूर्वाचार्याणां मतानि स्वीकृत्य सर्वत्रापि स्वाभिमतेन स्वचिन्तनेन अभिप्रायपुरस्सरं मतं प्रतिपादयन्ति इति अस्य ग्रन्थस्य वैशिष्ट्यमिति वक्तुं शक्यते। यथा इतोपि किञ्चित् उदाहरणं यदि स्वीकरणीयं चेत् अध्यायस्वरूपं यदि अस्माभिः आदौ अवलोकितं तदपि स्वचिन्तनानूनं विद्यते। एवं प्रकारेण अध्यायविभागः ब्रह्मसूत्रे अपि अस्माभिः न प्राप्यते, किन्तु आचार्यैः विशिष्य किञ्चित् बुद्धौ उद्दिष्टं निधाय एवं प्रकारेण अध्यायविभागः अत्र प्रदर्शितः वर्तते। अपि च यानि मतानि तत्र द्वितीयाध्यायस्य सन्दर्भे तृतीयाध्यायस्य सन्दर्भे उद्धृतानि सन्ति, तानि मतानि अपि संग्रहेण
साकल्येन समन्वयेन प्रदर्शितानि सन्ति। महापात्रवर्याः ब्रह्मणः कारणविषये तत्र व्याख्यानं व्यदधुः, अपि च तैः सः विचारः अत्यन्तं सूक्ष्मेक्षिकया प्रतिपादितः। मयापि ग्रन्थस्य अध्ययनावसरे अयं विषयः किञ्चित् विशिष्टतया अवलोकितः, लक्षितः। तस्मात् मतमिदं किञ्चित् वैशिष्ट्यं किं प्रतिपादयति अस्य ग्रन्थस्य वा ग्रन्थकर्तुः इति वक्तुमिच्छामि। यथा द्वे ब्रह्मणि वेदितव्ये सगुणं निर्गुणं चेति इति कृत्वा अग्रे यत् कारणमीमांसाया प्रतिपादिता वर्तते, तत्र शब्दसमन्वयलक्षणः शब्दविमर्शाध्यायः यः प्रथमः वर्तते अस्मिन् प्रकरणे, तत्र निरूढशब्दपादः इति यः पादः वर्तते, तत्र ब्रह्मणः लक्षणं यत् प्रतिपादितं तत्र अकारणम्, उपादानकारणं, निमित्तकारणं, कार्यञ्चेति भेदात् चतुर्लक्षणम् इति यत् ब्रह्मलक्षणं प्रतिपादितं वर्तते, तत् किञ्चित् वैशिष्ट्यपूर्णम् अत्र अस्माभिः अवलोकयितुं शक्यते। यथा अकारणं ब्रह्मलक्षणं गौडपादैः स्वीकृतमेव, उपादानम् इति केचन अन्ये स्वीकुर्वन्ति। उपादानं निमित्तं च इति ब्रह्मसूत्रे शङ्करादि आचार्यैः, शाङ्करभाष्ये रामानुजैः तत्र प्रतिपादितं वर्तते एव। चतुर्थमेदं कार्यम् इति यद् लक्षणं प्रतिपादितं वर्तते, तदस्य ग्रन्थस्य वैशिष्ट्यं प्रतिपादयति। अर्थात् अकारणम्, उपादानकारणं, निमित्तकारणं, कार्यं चेति भेदात् चतुर्लक्षणं ब्रह्मणः लक्षणं चतुर्लक्षणम् इति यत् प्रतिपादितं, तत्र गभीरः विचारः कश्चन निहितः वर्तते, यत् नवीनविचारः वर्तते। यत् कार्यमिति यत् लक्षणं ब्रह्मणः प्रतिपाद्यते, तत्र अविनाशित्वम् इत्यादि यः विचारः पूर्वं श्रुतिवाक्याधारेण तत्तद्भाष्येषु प्रतिपादितः वर्तते, सः कथमत्र सङ्गच्छते इति चेत् कार्यमिति दशाविशेषः इति गभीरार्थः अभिप्रेतः। अपि च हिरण्यगर्भरूपत्वेन कार्यब्रह्मत्वम् इत्यपि अत्र संक्षेपेण वक्तुं शक्यते। तस्मात् एकैकमपि पदं निरूढशब्दपादे यत् स्वीकृतं वर्तते, तदस्य ग्रन्थस्य ग्रन्थकर्तुश्च वैशिष्ट्यं प्रतिपादयति। यत् एतादृशं चतुर्लक्षणं यद्विहितं तत्र कार्यं ब्रह्म इति यदा प्रतिपाद्यते, तस्मिन् सन्दर्भे कश्चन गभीरः विचारः निहितः अस्ति, यः हिरण्यगर्भरूपत्वेन तस्य कार्यब्रह्मणः स्वरूपं प्रतिपादयति इति अस्माभिः अवबोद्धुं शक्यते। एवं नैके नवीनाः पक्षाः एतेषां मत प्रतिपादने तत्र तत्र बहुशः अवलोक्यन्ते अस्माभिः। निरूढशब्दपादे अग्रे अपि आत्मनः सच्चिदानन्दलक्षणं यदुक्तम्, अन्तरात्मनः सर्वान्तरलक्षणं यदुक्तम्, आकाशः नाम परायणलक्षणः, प्राणः नाम प्रस्तावलक्षणः, अपि च पुनः अष्टमे क्रमे प्राणः नाम इन्द्रप्रज्ञायुरमृतलक्षणः इत्येवं यत् प्रतिपादितम्, एतेषाम् आचार्याणां सूक्ष्मम् अध्ययनम् अपि च समीक्षायाः सारं प्रतिपादयति। यतोहि एकेन वाक्येन शब्दैश्च या निरुक्तिः अथवा यन् निर्वचनं तत्तत् पदार्थानां विहितं वर्तते, तदिमे आचार्याः अत्यन्तं दर्शनशास्त्रे निष्णाः, सर्वेषु अपि सम्प्रदायेषु अर्थात् भाष्येषु कृतभूरिपरिश्रमाः आसन् इति द्योतयति। विशेषणशब्दपादे अपि यानि विशेषणानि संगृह्य अत्र प्रतिपादितानि सन्ति, तानि विशेषणानि अपि ब्रह्मणः यानि विशेषणानि विशेषणशब्दपादे प्रतिपादितानि सन्ति, तानि अपि वैशिष्ट्यपूर्णानि सन्ति। यथा अत्ताचराचरोदनः, मनोमयः प्राणशरीरो, भारूप आकाशात्मा, चक्षुषोऽनन्तरं चक्षुः, अन्तर्यामी, भूतयोनिः, वैश्वानरः, एते सर्वेपि शब्दाः, एतानि सर्वाणि अपि विशेषणानि सप्तैते जीवदेवता प्राणानुबन्धिनः कर्मावस्था परिवर्तितेश्वर प्रतीकाभिप्राय विशेषण शब्दाः इति सारांशतया आचार्याः वदन्ति। अर्थात् जीवदेवता प्राणानुबन्धिनः शब्दाः इमे सन्ति, कर्मावस्था परिवर्तित ईश्वर प्रतीकस्य अभिप्रायमपि द्योतयन्ति एतानि विशेषणानि। अतः तादृश विशेषणानि संगृह्य आचार्यैः अत्र प्रतिपादितानि सन्ति, यानि सर्वथापि श्रुतिप्रामाण्यम् अनुकुर्वन्ति। अग्रे
यदि पश्यामः चेत् ईश्वरात्मनोः भेदाभेदद्वैविध्यं प्रदर्शितं वर्तते। सूत्रेषु दर्शिताः याः विद्याः अधिकरणेषु प्रतिपादिताः सन्ति तासां संकलनं विधाय 40तम विद्यानाम् आवलिः प्रदर्शिता वर्तते। अपि च परमतनिरासपादे वेदान्तसिद्धान्तविरुद्धानि यानि दर्शनानि दृश्यन्ते तेषाम् अनुपपत्तिप्रदर्शनाय परमतनिरासो इति पादः तैः अत्र विशेषतया प्रतिपादितः वर्तते, यत्र प्राधानिकाः नाम सांख्याः कापिलाः आदौ निराकृताः, वैशेषिकाः काणादाः नाम औलुकाः, बौद्धाः जैनाः माहेश्वराः, भागवताश्च सप्रकृतिकेश्वरकारणिकाः भागवताः इति एते वेदान्तविरुद्धाः षट्सिद्धान्ताः इह विविच्य निरस्यन्ते इति एतस्य पादस्य सारः तैः तत्र प्रदत्तः वर्तते। वस्तुतः भागवताः इति यः उल्लेखः अत्र परमतनिरासपादे कृतः वर्तते सः सन्दर्भः तत्र ब्रह्मसूत्रे वा भाष्यादिषु पाञ्चरात्राणां यत् खण्डनं कृतं वर्तते तदाधारेण कृतः इति दृश्यते। अन्ये च विषयाः तत्र सन्ति एव, कापिलादीनां खण्डनं तु सूत्राधारितं वर्तते एव, किन्तु यः भागवताः इति सप्रकृतिक ईश्वरकारणिकाः इति भागवताः इति अयं शब्दः प्रयुक्तः सः पाञ्चरात्राणां यत् खण्डनं तत्र कृतं वर्तते ब्रह्मसूत्रादिषु तदाधारेण भागवताः इति अत्र प्रतिपादनं कृतं वर्तते। अर्थात् प्रतिवादिनः ये सन्ति तेषाम् आक्षेपाः के, तेषाम् आक्षेपानां च श्रुतिप्रामाण्यपुरस्सरं समीक्षां विधाय निराकरणमपि अत्र प्रदर्शितं वर्तते। यथा एकैकमपि यदि पश्यामः चेत् अन्ते तैः क्रमशः एकैकस्य अपि नामकरणमपि विहितं वर्तते। बहुधा तत्र सः विषयः अत्यन्तं सूक्ष्मः, यथा च मया उक्तम् एकैकमपि पदं स्वतन्त्रवाक्यार्थविचारं प्रस्तौति। ईश्वरात्मनो निरुक्तद्वैविध्यम्, ईश्वरात्मनो भेदाभेदद्वैविध्यं, तत्रापि पुनः शङ्करमते ईश्वरात्मनो निर्विशेषत्वं, निर्विशेषैकानान्ते च तस्मिन् भेदावसान मिथ्यात्वं। पुनः रामानुजमत विचारः प्रस्तुतः, रामानुजमते ईश्वरात्मनः सर्वदोषास्पृष्टानन्तकल्याणगुणकत्वं, शङ्करमते निर्विशेषा भेदे भेदव्यवहारोपपादनं, रामानुजमते विशिष्टा भेदे विशेषण भेदात् भेदव्यवहारोपपादनं, शङ्करमते ईश्वरात्मनः सर्वप्रभवत्वे आत्मातिरिक्तत्वाभावः ईश्वरस्य फलप्रयोजकत्वं, रामानुजमते ईश्वरातीतरिक्तपरतत्वभावः। इत्थं समग्रस्यापि ग्रन्थस्य अवलोकनेन एवं वक्तुं शक्यते यत् अयं ग्रन्थः समीक्षायाः एकम् उत्तमम् उदाहरणं वर्तते। शोधदृष्टिं प्राप्तुं ये च शोधच्छात्राः प्रयासरताः सन्ति ते एतादृशानां समीक्षाग्रन्थानाम् अध्ययनं नूनं कुर्युः, येन शोध समीक्षा कथं स्यात् इत्येतत् उत्कृष्टम् उदाहरणम् अस्माभिः अत्र द्रष्टुं शक्यते। वस्तुतः अस्माकं प्रत्येकोऽपि एकैकः शास्त्रग्रन्थः शोधप्रविधिम् आधारेण एव, तन्त्रयुक्ति आधारेण एव प्रतिपादितः वर्तते। तस्मात् पूर्वमतानि उद्धृत्य पूर्वाचार्याणां मतप्रतिपादनपुरस्सरं तेषां खण्डनं विधाय कथञ्च सारांशः प्रतिपाद्यते इत्थं या पद्धतिः, या परिपाटी शोधस्य अस्माकं प्राचीनग्रन्थेषु समुपलभ्यते सा अनवरतम् अत्र आधुनिके काले अपि अक्षुण्णतया प्रवर्तिता, आचार्यैः च स्वकीय मतप्रकटनावसरे ग्रन्थेऽस्मिन् विचारिता दृश्यते। साहित्यिकाः वयं वदामः कुतो वा नूतनं वस्तु वयमुत्प्रेक्षितुं क्षमाः, वचो विन्यास वैचित्र्यम् इदमत्र विचार्यताम्। केवलं वचो विन्यास वैचित्र्येण मनोरञ्जनं विधाय काव्यानि लौकिकानन्दे अलौकिकानन्दे च प्रेरयन्ति, किन्तु वचो विन्यासः शोध प्रविधि पुरस्सरं कथं स्यात्, आक्षेपस्य समाधानं व्याख्यानं पञ्चधस्मृतम् इति येन क्रमेण पूर्वाचार्याणां मतानि संगृहीतानि, यथा च श्रुतिप्रामाण्यपुरस्सरं तत्र मत निराकरणं कृतं वर्तते, यथा च साकल्येन समग्रेण
स्वाभिमतपुरस्सरम् अभिप्रायः प्रदर्शितः वर्तते। एषः उत्कृष्टतया शोधदृष्टेः द्योतनं करोति। अतः संक्षेपेण एवं वक्तुं शक्यते यत् ब्रह्मसूत्रेषु अधिकरणेषु च विचारितानां विचाराणाम् अयं संग्रहः वर्तते, यत्र च आचार्याणां विशिष्टं किञ्चित् मतमपि तैः प्रदत्तं वर्तते। अतः अधिकरणसारसंग्रहः इति एतस्य ग्रन्थस्य अस्माभिः स्वीकारः कर्तुं शक्यते। ब्रह्ममीमांसायाः परिष्कारार्थं 16 पादेषु पदार्थानां याः विचारः कृतः वर्तते, अधिकरणे च यानि सूत्राणि संगृह्य सारः प्रतिपादितः वर्तते, सः अधिकरणसारसंग्रहः एतस्मिन् प्रकरणे एतस्मिन् अध्याये अस्माभिः अवलोकयितुं शक्यते इति केवलं स्वरूपविचारः मया ग्रन्थस्यास्य कृतः। यतः